अथ श्री एकदन्त शरणागति स्तोत्रम्। देवर्षय उचुः सदात्मरूपं सकलादिभूतं मयायिनं सोऽहमचिन्त्य बोधम् अनादिमध्यान्तविहीनमेकं तमेकदन्तं शरणं व्रजामः। अनन्तचिद्रूपमयं गणेशं मभेदभेदादिविहीनमाद्यं हृदि प्रकाशस्य धरं स्वधिस्थं तमेकदन्तं शरणं व्रजामः। समाधिस्थं हृदि योनिनां यं प्रकाशरूपेण विभातमेतं सदा निरालम्बसमाधिगम्यं तमेकदन्तं शरणं व्रजामः। स्वबिम्बभावेन विशालयुक्तां प्रत्यक्षमायां विविधस्वरूपां स्ववीर्यकं तत्र ददाति यो वै तमेकदन्तं शरणं व्रजामः। त्वदीयवीर्येण समर्थभूत स्वमायया सञ्चरितं च विश्वं तुरीयकं ह्यात्मप्रतीतिसंज्ञं तमेकदन्तं शरणं व्रजामः। त्वदीयसत्ताधरमेकदन्तं गुणेश्वरं यं गुणबोधितारं भजन्तमत्यन्तमजं त्रिसन्ध्यं तमेकदन्तं शरणं व्रजामः। ततस्त्वया प्रेरितनादकेन सुषुप्तिसंज्ञं रचितं जगत् वै समानरूपं ह्युभयत्र संस्थं तमेकदन्तं शरणं व्रजामः। तदेव विश्वं कृपया प्रभूतं द्विभावमादौ तमसा विभान्तम् अनेकरूपं च तथैकभूतं तमेकदन्तं शरणं व्रजामः। ततस्त्वया प्रेरितकेन सृष्टं बभूव सूक्ष्मं जगदेकसंस्थं सुसात्विकं स्वप्नमनन्तमाद्यं तमेकदन्तं शरणं व्रजामः। तदेव स्वप्नं तपसा गणेशं सुसिद्ध्यरूपं विविधं बभूव सदैकरूपं कृपया च तेद्य तमेकदन्तं शरणं व्रजामः। त्वदाज्ञया तेन त्वया हृदिस्थं तथा सुसृष्टं जगदंशरूपं विभिन्नजाग्रन्मयमं प्रमेयं तमेकदन्तं शरणं व्रजामः। तदेव जाग्रद्दजसा विभातं विलोकितं त्वत्कृपया स्मृतेन बभूव भिन्नं च सदैकरूपं तमेकदन्तं शरणं व्रजामः। सदैव सृष्टिप्रकृतिस्वभात तदन्तरे त्वं च विभासि नित्यं धिया प्रदाता गणनाथ एकः तमेकदन्तं शरणं व्रजामः। त्वदाज्ञया भान्ति ग्रहाश्च सर्वे प्रकाशरूपाणि विभान्ति खेवै भ्रमन्ति नित्यं स्वविहारकार्या तमेकदन्तं शरणं व्रजामः। त्वदाज्ञया सृष्टिकरो विधाज्ञा त्वदाज्ञया पालक एकविष्णुः त्वदाज्ञया संहरको हरोऽपि तमेकदन्तं शरणं व्रजामः। यदाज्ञया भूमिजलेऽत्र संस्थे यदाज्ञयापः प्रवहन्ति नद्यः स्वतीर्थसंस्थश्च कृतः समुद्रः तमेकदन्तं शरणं व्रजामः।
यदा यया देवगणादिविस्था ददन्ति वै कर्मफलानि नित्यं यदा यया शैलगणाः स्थिरा वै तमेकदन्तं शरणं व्रजामः यदा यया शेषधराधरो वै यदा यया मोहप्रदश्च कामः यदा यया कालधरोर्यमा च तमेकदन्तं शरणं व्रजामः यदा यया वाति विभाति वायुः यदा ययाग्निर्जठरादिसंस्थः यदा ययेदं सचराचरं च तमेकदन्तं शरणं व्रजामः यदन्तरे संस्थितमेकदन्तं तदा यया सर्वमिदं विभाति अनन्तरूपं हृदि बोधकं यः तमेकदन्तं शरणं व्रजामः सुयोगिनो योगबलेन सान्ध्यं प्रकुर्वते कः स्तवनेन स्तोति अतः प्रणामेन सुसिद्धिदोस्तु तमेकदन्तं शरणं व्रजामः गृत्समद उवाचः एवं स्तुत्वा गणेशानं देवाः समुनयः प्रभुं तुष्टिभावं प्रपद्यैव न नृत्युर्हसंयुतः सतानुवाच प्रीतात्मा देवर्षीणां स्त्वेन वै एकदंस्तो महाभागो देवर्षीन् भक्तवत्सलः एकदन्त उवाच स्तोत्रेणाहं प्रसन्नोऽस्मि सुराः सर्षिगणाः किल वरदोऽहं वृणुतवो दास्यामि मनसि स्फीतं भवत्कृतं मदीयं यत् स्तोत्रं प्रीतिप्रदं च तत् भविष्यति न सन्देहः सर्वसिद्धिप्रदायकं यं यमिच्छति तं तं वै दास्यामि स्तोत्रपाठतः पुत्रपौत्रादिकं सर्वं कलत्रं धनधान्यकं गजास्वादिकमत्यन्तं राज्यभोगादिकं ध्रुवं भुक्तिं मुक्तिं च योगं वै लभते शान्तिदायकं मारणोच्चाटनादिनी राजबन्धादिकं च यत् पठत्वां शृण्वतां नृणां भवेच्च बन्धहीनता एकविंशतिवारं यः श्लोकानेवैकविंशतीन् पठेच्च हृदि मां स्मृत्वा दिनादित्वेकविंशतिं न तस्य दुर्लभं किञ्चित् त्रिषु लोकेषु वै भवेत् असाध्यं साधयेन्मर्त्यः सर्वत्र विजयी भवेत् नित्यं यः पठति स्तोत्रं ब्रह्मभूतः स वै नरः तस्य दर्शनतः सर्वे देवाः पूता भवन्ति च। अथ श्री प्रदोषस्तोत्राष्टकम्। श्रीगणेशाय नमः। सत्यं ब्रवीमि परलोकहितं ब्रवीमि सारं ब्रवीम्युपनिषदृदयं ब्रवीमि संसारमुल्बणमसारमवाप्य जन्तोः सारोऽयमेश्वरपदाम्बुरुहस्य सेवा येनार्चयन्ति गिरिशं समये प्रदोषे येनार्चितं शिवमपि प्रणमन्ति चान्ये एतत् कथां श्रुतिपुटैर्न पिबन्ति मूढाः ते जन्म जन्म मनसु भवन्ति नरा दरिद्राः ये वै प्रदोषसमये परमेश्वरस्य कुर्वन्त्यनन्यमनसो घ्रिसरोजपूजां नित्यं प्रविद्य धनधान्यकलत्रपुत्र सौभाग्यसम्पदधिकास्त इहैव लोके कैलासशैलभुवने त्रिजगज्जनित्रीं
गौरीं निवेश्य कनकाचितरत्नपीठे नित्यं विधातुमभिवाञ्छति शूलपाणौ देवः प्रदोषसमयेऽनुभजन्ति सर्वे वाग्देवी धृतवल्लकी शतमखो वेणुं दधस्पङ्कजौ स्तालोकेद्रकरो रमा भगवती गेयप्रयोगान्विता विष्णुः सान्द्रमृदङ्गवादनपुटैर्देवः समन्ता स्थितः सेवन्ति तमनुप्रदोषसमये देवं मृडानी पतिं गन्धर्वयक्षपतगोरगसिद्धसाध्य विद्याधरामरवराप्सरसां गणाश्च येन्ये त्रिलोकनिलया सहभूतवर्गः प्राप्ते प्रदोषसमये हरपार्श्वसंस्थः अतः प्रदोषे शिव एक एव पूज्योऽथ नान्ये हरिपद्मजाद्यः तस्मिन् महेशे विधने ज्यमाने सर्वे प्रसीदन्ति सुराधिनाथः एष ते तनयः पूर्व जन्मनि ब्रह्मणोत्तमः प्रतिगहर्वयोनिन्येन दानाद्यः सुकर्मभिः अतो दारिद्र्यमापन्नः पुत्रस्ते द्विजभामिनी तद्योपरिहारार्थं शरणं यातु शङ्करम्। अथ श्री प्रदोषस्तोत्रम्। जय देव जगन्नाथ जय शङ्कर शाश्वत जय सर्वसुराध्यक्ष जय सर्वसुरार्चित जय सर्वगुणातीत जय सर्ववरप्रद जय नित्यनिराधार जय विश्वम्भराव्यय जय विश्वेकवन्द्येश जय नागेन्द्रभूषण जय गौरीपते शम्भो जय चन्द्रार्धशेखर जय कोट्यर्कसङ्काश जयानन्तगुणाश्रय जय भद्रविरूपाक्ष जयाचिन्त्यनिरञ्जन जयनाथ कृपासिन्धो जय भक्तार्तिभञ्जन जय दुस्तरसंसार सागरोत्तारण प्रभो प्रसीद मे महादेव संसारार्तस्य विद्यतः सर्वपापक्षयं कृत्वा रक्ष मां परमेश्वर महादारिद्र्यमग्नस्य महापापहतस्य च महाशोकनिविष्टस्य महारोगातुरस्य च ऋणभारपतितस्य दह्यमानस्य कर्मभिः ग्रहे प्रपीड्यमानस्य प्रसीद मम शङ्कर दारिद्र्यः प्रार्थयेद्वेवं प्रदोषे गिरिजापतिम् आर्ताढ्यो वाथ राजावो प्रार्थयेद्वेवमीश्वरम् दीर्घमायुः सदारोग्यं कोशवृद्धिर्बलोन्नतिः ममास्तु नित्यमानन्दः प्रसादात् तव शङ्कर शत्रवः संक्षयं यान्तु प्रसीदन्तु मम प्रजः नश्यन्तु दस्यवो राष्ट्रे जनः सन्तु निरापदः दुर्भिक्षमारिसन्तापः समं यान्तु महीतले सर्वसस्य समृद्धिश्च भूयात् सुखमया दिशः एवमाराधयेद्वेवं पूजान्ते गिरिजापतिं ब्राह्मणान् भोजयेत् पाश्च दक्षिणाभिश्च पूजयेत् सर्वपापक्षयकरी सर्वरोगनिवारिणी शिवपूजा मया ख्याता सर्वाभीष्टफलप्रदा। अथ श्री एकदन्त शरणागतिस्तोत्रम्। देवर्षय ऊचुः सदात्मरूपं सकलादिभूतं मयायिनं सोऽहमचिन्त्य बोधम् अनादिमध्यान्तविहीनमेकं तमेकदन्तं शरणं व्रजामः अनन्तचिद्रूपमयं गणेशं मभेदभेदादिविहीनमाद्यं हृदि प्रकाशस्य धरं स्वधिस्थं
तमेकदन्तं शरणं व्रजामः समाधिस्थं हृदि योनिनां यं प्रकाशरूपेण विभातमेतं सदा निरालम्बसमाधिगम्यं तमेकदन्तं शरणं व्रजामः स्वबिम्बभावेन विशालयुक्तां प्रत्यक्षमायां विविधस्वरूपां स्ववीर्यकं तत्र ददाति यो वै तमेकदन्तं शरणं व्रजामः त्वदीयवीर्येण समर्थभूत स्वमायया सञ्चरितं च विश्वं तुरीयकं ह्यात्मप्रतीतिसंज्ञं तमेकदन्तं शरणं व्रजामः त्वदीयसत्ताधरमेकदन्तं गुणेश्वरं यं गुणबोधितारं भजन्तमत्यन्तमजं त्रिसन्ध्यं तमेकदन्तं शरणं व्रजामः ततस्त्वया प्रेरितनादकेन सुषुप्तिसंज्ञं रचितं जगत् वै समानरूपं ह्युभयत्र संस्थं तमेकदन्तं शरणं व्रजामः तदेव विश्वं कृपया प्रभूतं द्विभावमादौ तमसा विभान्तम् अनेकरूपं च तथैकभूतं तमेकदन्तं शरणं व्रजामः ततस्त्वया प्रेरितकेन सृष्टं बभूव सूक्ष्मं जगदेकसंस्थं सुसात्विकं स्वप्नमनन्तमाद्यं तमेकदन्तं शरणं व्रजामः तदेव स्वप्नं तपसा गणेशं सुसिद्ध्यरूपं विविधं बभूव सदैकरूपं कृपया च तेद्य तमेकदन्तं शरणं व्रजामः त्वदाज्ञया तेन त्वया हृदिस्थं तथा सुसृष्टं जगदंशरूपं विभिन्नजाग्रन्मयमं प्रमेयं तमेकदन्तं शरणं व्रजामः तदेव जाग्रद्दजसा विभातं विलोकितं त्वत्कृपया स्मृतेन बभूव भिन्नं च सदैकरूपं तमेकदन्तं शरणं व्रजामः सदैव सृष्टिप्रकृतिस्वभात तदन्तरे त्वं च विभासि नित्यं धिया प्रदाता गणनाथ एकः तमेकदन्तं शरणं व्रजामः त्वदाज्ञया भान्ति ग्रहाश्च सर्वे प्रकाशरूपाणि विभान्ति खेवै भ्रमन्ति नित्यं स्वविहारकार्या तमेकदन्तं शरणं व्रजामः त्वदाज्ञया सृष्टिकरो विधाज्ञा त्वदाज्ञया पालक एकविष्णुः त्वदाज्ञया संहरको हरोऽपि तमेकदन्तं शरणं व्रजामः यदाज्ञया भूमिजलेऽत्र संस्थे यदाज्ञयापः प्रवहन्ति नद्यः स्वतीर्थसंस्थश्च कृतः समुद्रः तमेकदन्तं शरणं व्रजामः यदाज्ञया देवगणादिविस्था ददन्ति वै कर्मफलानि नित्यं यदाज्ञया शैलगणः स्थिरा वै तमेकदन्तं शरणं व्रजामः यदाज्ञया शेषधराधरो वै यदाज्ञया मोहप्रदश्च कामः यदाज्ञया कालधरोर्यमा च तमेकदन्तं शरणं व्रजामः यदाज्ञया वाति विभाति वायुः यदाज्ञयाग्निर्जठरादिसंस्थः
यदा ज्ञयेदं सचराचरं च तमेकदन्तं शरणं व्रजामः यदन्तरे संस्थितमेकदन्तं तदाज्ञया सर्वमिदं विभाति अनन्तरूपं हृदि बोधकं यः तमेकदन्तं शरणं व्रजामः सुयोगिनो योगबलेन सान्ध्यं प्रकुर्वते कः स्तवनेन स्तोति अतः प्रणामेन सुसिद्धिदोस्तु तमेकदन्तं शरणं व्रजामः। कृत्समद उवाचः एवं स्तुत्वा गणेशानं देवाः समुनयः प्रभुं तुष्टिभावं प्रपद्यैव न नृत्युर्हसंयुतः सतानुवाच प्रीतात्मा देवर्षीणां स्त्वेन वै एकदंस्तो महाभागो देवर्षीन् भक्तवत्सलः। एकदन्त उवाच स्तोत्रेणाहं प्रसन्नोऽस्मि सुराः सर्षिगणाः किल वरदोऽहं वृणुतवो दास्यामि मनसि स्फीतं भवत्कृतं मदीयं यत् स्तोत्रं प्रीतिप्रदं च तत् भविष्यति न सन्देहः सर्वसिद्धिप्रदायकं यं यमिच्छति तं तं वै दास्यामि स्तोत्रपाठतः पुत्रपौत्रादिकं सर्वं कलत्रं धनधान्यकं गजास्वादिकमत्यन्तं राज्यभोगादिकं ध्रुवं भुक्तिं मुक्तिं च योगं वै लभते शान्तिदायकं मारणोच्चाटनादिनी राजबन्धादिकं च यत् पठत्वां शृण्वतां नृणां भवेच्च बन्धहीनता। एकविंशतिवारं यः श्लोकानेवैकविंशतीन् पठेच्च हृदि मां स्मृत्वा दिनादित्वेकविंशतिं न तस्य दुर्लभं किञ्चित् त्रिषु लोकेषु वै भवेत् असाध्यं साधयेन्मर्त्यः सर्वत्र विजयी भवेत्। नित्यं यः पठति स्तोत्रं ब्रह्मभूतः स वै नरः तस्य दर्शनतः सर्वे देवाः पूता भवन्ति च। अथ श्री प्रदोषस्तोत्राष्टकम्। श्रीगणेशाय नमः। सत्यं ब्रवीमि परलोकहितं ब्रवीमि सारं ब्रवीम्युपनिषदृदयं ब्रवीमि संसारमुल्बणमसारमवाप्य जन्तोः सारोऽयमेश्वरपदाम्बुरुहस्य सेवा येनार्चयन्ति गिरिशं समये प्रदोषे येनार्चितं शिवमपि प्रणमन्ति चान्ये एतत् कथां श्रुतिपुटैर्न पिबन्ति मूढाः ते जन्म जन्म मनसु भवन्ति नरा दरिद्राः ये वै प्रदोषसमये परमेश्वरस्य कुर्वन्त्यनन्यमनसो घ्रिसरोजपूजां नित्यं प्रविद्य धनधान्यकलत्रपुत्र सौभाग्यसम्पदधिकास्त इहैव लोके कैलासशैलभुवने त्रिजगज्जनित्रीं गौरीं निवेश्य कनकाचितरत्नपीठे नित्यं विधातुमभिवाञ्छति शूलपाणौ देवः प्रदोषसमयेऽनुभजन्ति सर्वे वाग्देवी धृतवल्लकी शतमखो वेणुं दधस्पङ्कजौ स्तालोकेद्रकरो रमा भगवती गेयप्रयोगान्विता विष्णुः सान्द्रमृदङ्गवादनपुटैर्देवाः समन्ताः स्थिताः सेवन्ति तमनुप्रदोषसमये देवं मृडानीपतिं गन्धर्वयक्षपतगोरगसिद्धसाध्य विद्याधरामरवराप्सरसां गणाश्च
येन्ये त्रिलोकनिलया सहभूतवर्गः प्राप्ते प्रदोषसमये हरपार्श्वसंस्थः अतः प्रदोषे शिव एक एव पूज्योऽथ नान्ये हरिपद्मजाद्यः तस्मिन् महेशे विधने ज्यमाने सर्वे प्रसीदन्ति सुराधिनाथः एष ते तनयः पूर्व जन्मनि ब्रह्मणोत्तमः प्रतिगहर्वयोनिन्येन दानाद्यः सुकर्मभिः अतो दारिद्र्यमापन्नः पुत्रस्ते द्विजभामिनी तद्योपरिहारार्थं शरणं यातु शङ्करम्। अथ श्री प्रदोषस्तोत्रम्। जय देव जगन्नाथ जय शंकर शाश्वत जय सर्वसुराध्यक्ष जय सर्वसुरार्चित जय सर्वगुणातीत जय सर्ववरप्रद जय नित्य निराधार जय विश्वम्भराव्यय जय विश्वेकवन्द्येश जय नागेन्द्रभूषण जय गौरीपते शम्भो जय चन्द्रार्धशेखर जय कोट्यर्कसङ्काश जयानन्तगुणाश्रय जय भद्रविरूपाक्ष जयाचिन्त्य निरञ्जन जय नाथ कृपासिन्धो जय भक्तार्तिभञ्जन जय दुस्तर संसार सागरोत्तारण प्रभो प्रसीद मे महादेव संसारार्तस्य विद्यतः सर्वपापक्षयं कृत्वा रक्ष मां परमेश्वर महादारिद्र्यमग्नस्य महापापहतस्य च महाशोकनिविष्टस्य महारोगातुरस्य च ऋणभारपतितस्य दह्यमानस्य कर्मभिः ग्रहे प्रपीड्यमानस्य प्रसीद मम शङ्कर दारिद्रः प्रार्थयेद्वेवं प्रदोषे गिरिजापतिम् आर्ताढ्यो वाथ राजावो प्रार्थयेद्वेवमीश्वरम् दीर्घमायुः सदारोग्यं कोशवृद्धिर्बलोन्नतिः ममास्तु नित्यमानन्दः प्रसादात् तव शङ्कर शत्रवः संक्षयं यान्तु प्रसीदन्तु मम प्रजः नश्यन्तु दस्यवो राष्ट्रे जनः सन्तु निरापदः दुर्भिक्षमारिसन्तापः समं यान्तु महीतले सर्वसस्य समृद्धिश्च भूयात् सुखमया दिशः एवमाराधयेद्वेवं पूजान्ते गिरिजापतिं ब्राह्मणान् भोजयेत् पाश्चात् दक्षिणाभिश्च पूजयेत् सर्वपापक्षयकरी सर्वरोगनिवारिणी शिवपूजा मया ख्याता सर्वाभीष्टफलप्रदा। अथ श्री एकदन्त शरणागतिस्तोत्रम्। देवर्षय ऊचुः सदात्मरूपं सकलादिभूतं मयायिनं सोऽहमचिन्त्य बोधम् अनादिमध्यान्तविहीनमेकं तमेकदन्तं शरणं व्रजामः अनन्तचिद्रूपमयं गणेशं मभेदभेदादिविहीनमाद्यं हृदि प्रकाशस्य धरं स्वधिस्थं तमेकदन्तं शरणं व्रजामः समाधिस्थं हृदि योनिनाम्यं प्रकाशरूपेण विभातमेतं सदा निरालम्बसमाधिगम्यं तमेकदन्तं शरणं व्रजामः स्वबिम्बभावेन विशालयुक्तां प्रत्यक्षमायां विविधस्वरूपां स्ववीर्यकं तत्र ददाति यो वै तमेकदन्तं शरणं व्रजामः त्वदीयवीर्येण समर्थभूत स्वमायया सञ्चरितं च विश्वं
तुरीयकं ह्यात्मप्रतीतिसंज्ञं तमेकदन्तं शरणं व्रजामः त्वदीयसत्ताधरमेकदन्तं गुणेश्वरं यं गुणबोधितारं भजन्तमत्यन्तमजं त्रिसन्ध्यं तमेकदन्तं शरणं व्रजामः ततस्त्वया प्रेरितनादकेन सुषुप्तिसंज्ञं रचितं जगत् वै समानरूपं ह्युभयत्र संस्थं तमेकदन्तं शरणं व्रजामः तदेव विश्वं कृपया प्रभूतं द्विभावमादौ तमसा विभान्तम् अनेकरूपं च तथैकभूतं तमेकदन्तं शरणं व्रजामः ततस्त्वया प्रेरितकेन सृष्टं बभूव सूक्ष्मं जगदेकसंस्थं सुसात्विकं स्वप्नमनन्तमाद्यं तमेकदन्तं शरणं व्रजामः तदेव स्वप्नं तपसा गणेशं सुसिद्ध्यरूपं विविधं बभूव सदैकरूपं कृपया च तेद्य तमेकदन्तं शरणं व्रजामः त्वदाज्ञया तेन त्वया हृदिस्थं तथा सुसृष्टं जगदंशरूपम् विभिन्नजाग्रन्मयमं प्रमेयं तमेकदन्तं शरणं व्रजामः तदेव जाग्रद्दजसा विभातं विलोकितं त्वत्कृपया स्मृतेन बभूव भिन्नं च सदैकरूपं तमेकदन्तं शरणं व्रजामः सदैव सृष्टिप्रकृतिस्वभात तदन्तरे त्वं च विभासि नित्यं धिया प्रदाता गणनाथ एकः तमेकदन्तं शरणं व्रजामः त्वदाज्ञया भान्ति ग्रहाश्च सर्वे प्रकाशरूपाणि विभान्ति खेवै भ्रमन्ति नित्यं स्वविहारकार्या तमेकदन्तं शरणं व्रजामः त्वदाज्ञया सृष्टिकरो विधाज्ञा त्वदाज्ञया पालक एकविष्णुः त्वदाज्ञया संहरको हरोऽपि तमेकदन्तं शरणं व्रजामः यदाज्ञया भूमिजलेऽत्र संस्थे यदाज्ञयापः प्रवहन्ति नद्यः स्वतीर्थसंस्थश्च कृतः समुद्रः तमेकदन्तं शरणं व्रजामः यदाज्ञया देवगणादिविस्था ददन्ति वै कर्मफलानि नित्यं यदाज्ञया शैलगणः स्थिरा वै तमेकदन्तं शरणं व्रजामः यदाज्ञया शेषधराधरो वै यदाज्ञया मोहप्रदश्च कामः यदाज्ञया कालधरोर्यमा च तमेकदन्तं शरणं व्रजामः यदाज्ञया वाति विभाति वायुः यदाज्ञयाग्निर्जठरादिसंस्थः यदाज्ञयेदं सचराचरं च तमेकदन्तं शरणं व्रजामः यदन्तरे संस्थितमेकदन्तं तदाज्ञया सर्वमिदं विभाति अनन्तरूपं हृदि बोधकं यः तमेकदन्तं शरणं व्रजामः सुयोगिनो योगबलेन सान्ध्यं प्रकुर्वते कः स्तवनेन स्तोति अतः प्रणामेन सुसिद्धिदोस्तु तमेकदन्तं शरणं व्रजामः गृत्समद उवाचः एवं स्तुत्वा गणेशानं
देवाः समुनयः प्रभुं तुष्टिभावं प्रपद्यैव न नृत्युर्हसंयुतः सतानुवाच प्रीतात्मा देवर्षीणां स्त्ववेन वै एकदंस्तो महाभागो देवर्षीन् भक्तवत्सलः एकदन्त उवाच स्तोत्रेणाहं प्रसन्नोऽस्मि सुराः सर्षिगणाः किल वरदोऽहं वृणुतवो दास्यामि मनसि स्फीतं भवत्कृतं मदीयं यत् स्तोत्रं प्रीतिप्रदं च तत् भविष्यति न सन्देहः सर्वसिद्धिप्रदायकम् यं यमिच्छति तं तं वै दास्यामि स्तोत्रपाठतः पुत्रपौत्रादिकं सर्वं कलत्रं धनधान्यकं गजास्वादिकमत्यन्तं राज्यभोगादिकं ध्रुवं भुक्तिं मुक्तिं च योगं वै लभते शान्तिदायकं मारणोच्चाटनादिनी राजबन्धादिकं च यत् पठत्वां शृण्वतां नृणां भवेच्च बन्धहीनता एकविंशतिवारं यः श्लोकानेवैकविंशतीन् पठेच्च हृदि मां स्मृत्वा दिनादित्वेकविंशतिं न तस्य दुर्लभं किञ्चित् त्रिषु लोकेषु वै भवेत् असाध्यं साधयेन्मर्त्यः सर्वत्र विजयी भवेत् नित्यं यः पठति स्तोत्रं ब्रह्मभूतः स वै नरः तस्य दर्शनतः सर्वे देवाः पूता भवन्ति च। अथ श्री प्रदोषस्तोत्राष्टकम्। श्रीगणेशाय नमः। सत्यं ब्रवीमि परलोकहितं ब्रवीमि सारं ब्रवीम्युपनिषदृदयं ब्रवीमि संसारमुल्बणमसारमवाप्य जन्तोः सारोऽयमीश्वरपदाम्बुरुहस्य सेवा येनार्चयन्ति गिरिशं समये प्रदोषे येनार्चितं शिवमपि प्रणमन्ति चान्ये एतत्कथां श्रुतिपुटैर्न पिबन्ति मूढास्ते जन्म जन्म मनसु भवन्ति नरा दरिद्राः ये वै प्रदोषसमये परमेश्वरस्य कुर्वन्त्यनन्यमनसो घ्रिसरोजपूजां नित्यं प्रविद्य धनधान्यकलत्रपुत्र सौभाग्यसम्पदधिकास्त इहैव लोके कैलासशैलभुवने त्रिजगज्जनित्रीं गौरीं निवेश्य कनकाचितरत्नपीठे नित्यं विधातुमभिवाञ्छति शूलपाणौ देवाः प्रदोषसमयेऽनुभजन्ति सर्वे वाग्देवी धृतवल्लकी शतमखो वेणुं दधस्पङ्कजौ स्तालोकेद्रकरो रमा भगवती गेयप्रयोगान्विता विष्णुः सान्द्रमृदङ्गवादनपुटैर्देवाः समन्ताः स्थिताः सेवन्ति तमनुप्रदोषसमये देवं मृडानीपतिं गन्धर्वयक्षपतगोरगसिद्धसाध्य विद्याधरामरवराप्सरसां गणाश्च येन्ये त्रिलोकनिलया सहभूतवर्गः प्राप्ते प्रदोषसमये हरपार्श्वसंस्थः अतः प्रदोषे शिव एक एव पूज्योऽथ नान्ये हरिपद्मजाद्यः तस्मिन् महेशे विधने ज्यमाने सर्वे प्रसीदन्ति सुराधिनाथः एष ते तनयः पूर्व जन्मनि ब्रह्मणोत्तमः प्रतिगहर्वयोनिन्येन दानाद्यः सुकर्मभिः अतो दारिद्र्यमापन्नः पुत्रस्ते द्विजभामिनी तद्योपरिहारार्थं शरणं यातु शङ्करम्। अथ श्री
प्रदोषि स्तोत्रम्। जय देव जगन्नाथ जय शंकर शाश्वत, जय सर्वसुराध्यक्ष जय सर्वसुरार्चित, जय सर्वगुणातीत जय सर्ववरप्रद, जय नित्य निराधार जय विश्वम्भराव्यय, जय विश्वेकवन्द्येश जय नागेन्द्रभूषण, जय गौरीपते शम्भो जय चन्द्रार्धशेखर, जय कोट्यर्कसङ्कास जयानन्तगुणाश्रय, जय भद्रविरूपाक्ष जयाचिन्त्यनिरञ्जन, जय नाथ कृपासिन्धो जय भक्तार्तिभञ्जन, जय दुस्तरसंसार सागरोत्तारण प्रभो, प्रसीद मे महादेव संसारार्तस्य विद्यतः, सर्वपापक्षयं कृत्वा रक्ष मां परमेश्वर, महादारिद्र्यमग्नस्य महापापहतस्य च महाशोकनिविष्टस्य महारोगातुरस्य च ऋणभारपतितस्य दह्यमानस्य कर्मभिः ग्रहे प्रपीड्यमानस्य प्रसीद मम शङ्कर, दारिद्र्यः प्रार्थयेद्वेवं प्रदोषे गिरिजापतिम्, आर्ताढ्यो वाथ राजावो प्रार्थयेद्वेवमीश्वरम्, दीर्घमायुः सदारोग्यं कोशवृद्धिर्बलोन्नतिः, ममास्तु नित्यमानन्दः प्रसादात् तव शङ्कर, शत्रवः संक्षयं यान्तु प्रसीदन्तु मम प्रजः, नश्यन्तु दस्यवो राष्ट्रे जनः सन्तु निरापदः, दुर्भिक्षमारिसन्तापः समं यान्तु महीतले, सर्वसस्य समृद्धिश्च भूयात् सुखमया दिशः, एवमाराधयेद्वेवं पूजान्ते गिरिजापतिं, ब्राह्मणान् भोजयेत् पाश्च दक्षिणाभिश्च पूजयेत्, सर्वपापक्षयकरी सर्वरोगनिवारिणी शिवपूजा मया ख्याता सर्वाभीष्टफलप्रदा। अथ श्री एकदन्त शरणागतिस्तोत्रम्। देवर्षय ऊचुः सदात्मरूपं सकलादिभूतं मयायिनं सोऽहमचिन्त्य बोधम्, अनादिमध्यान्तविहीनमेकं तमेकदन्तं शरणं व्रजामः, अनन्तचिद्रूपमयं गणेशं मभेदभेदादिविहीनमाद्यं, हृदि प्रकाशस्य धरं स्वधिस्थं तमेकदन्तं शरणं व्रजामः, समाधिस्थं हृदि योनिनां यं प्रकाशरूपेण विभातमेतं, सदा निरालम्बसमाधिगम्यं तमेकदन्तं शरणं व्रजामः, स्वबिम्बभावेन विशालयुक्तां प्रत्यक्षमायां विविधस्वरूपां, स्ववीर्यकं तत्र ददाति यो वै तमेकदन्तं शरणं व्रजामः, त्वदीयवीर्येण समर्थभूत स्वमायया सञ्चरितं च विश्वं, तुरीयकं ह्यात्मप्रतीतिसंज्ञं तमेकदन्तं शरणं व्रजामः, त्वदीयसत्ताधरमेकदन्तं गुणेश्वरं यं गुणबोधितारं, भजन्तमत्यन्तमजं त्रिसन्ध्यं तमेकदन्तं शरणं व्रजामः, ततस्त्वया प्रेरितनादकेन सुषुप्तिसंज्ञं रचितं जगत् वै, समानरूपं ह्युभयत्र संस्थं तमेकदन्तं शरणं व्रजामः, तदेव विश्वं कृपया प्रभूतं
द्विभावमादौ तमसा विभान्तम् अनेकरूपं च तथैकभूतं तमेकदन्तं शरणं व्रजामः ततस्त्वया प्रेरितकेन सृष्टं बभूव सूक्ष्मं जगदेकसंस्थं सुसात्विकं स्वप्नमनन्तमाद्यं तमेकदन्तं शरणं व्रजामः तदेव स्वप्नं तपसा गणेशं सुसिद्ध्यरूपं विविधं बभूव सदैकरूपं कृपया च तेद्य तमेकदन्तं शरणं व्रजामः त्वदाज्ञया तेन त्वया हृदिस्थं तथा सुसृष्टं जगदंशरूपम् विभिन्नजाग्रन्मयमं प्रमेयं तमेकदन्तं शरणं व्रजामः तदेव जाग्रद्दजसा विभातं विलोकितं त्वत्कृपया स्मृतेन बभूव भिन्नं च सदैकरूपं तमेकदन्तं शरणं व्रजामः सदैव सृष्टिप्रकृतिस्वभात तदन्तरे त्वं च विभासि नित्यं धिया प्रदाता गणनाथ एकः तमेकदन्तं शरणं व्रजामः त्वदाज्ञया भान्ति ग्रहाश्च सर्वे प्रकाशरूपाणि विभान्ति खेवै भ्रमन्ति नित्यं स्वविहारकार्या तमेकदन्तं शरणं व्रजामः त्वदाज्ञया सृष्टिकरो विधाज्ञा त्वदाज्ञया पालक एकविष्णुः त्वदाज्ञया संहरको हरोऽपि तमेकदन्तं शरणं व्रजामः यदाज्ञया भूमिजलेऽत्र संस्थे यदाज्ञयापः प्रवहन्ति नद्यः स्वतीर्थसंस्थश्च कृतः समुद्रः तमेकदन्तं शरणं व्रजामः यदाज्ञया देवगणादिविस्था ददन्ति वै कर्मफलानि नित्यं यदाज्ञया शैलगणाः स्थिरा वै तमेकदन्तं शरणं व्रजामः यदाज्ञया शेषधराधरो वै यदाज्ञया मोहप्रदश्च कामः यदाज्ञया कालधरोर्यमा च तमेकदन्तं शरणं व्रजामः यदाज्ञया वाति विभाति वायुः यदाज्ञयाग्निर्जठरादिसंस्थः यदाज्ञयेदं सचराचरं च तमेकदन्तं शरणं व्रजामः यदन्तरे संस्थितमेकदन्तं तदाज्ञया सर्वमिदं विभाति अनन्तरूपं हृदि बोधकं यः तमेकदन्तं शरणं व्रजामः सुयोगिनो योगबलेन सान्ध्यं प्रकुर्वते कः स्तवनेन स्तोति अतः प्रणामेन सुसिद्धिदोस्तु तमेकदन्तं शरणं व्रजामः गृत्समद उवाचः एवं स्तुत्वा गणेशानं देवाः समुनयः प्रभुं तुष्टिभावं प्रपद्यैव न नृत्युर्हसंयुतः सतानुवाच प्रीतात्मा देवर्षीणां स्तवेन वै एकदंस्तो महाभागो देवर्षिन् भक्तवत्सलः एकदन्त उवाच स्तोत्रेणाहं प्रसन्नोऽस्मि सुराः सर्षिगणाः किल वरदोऽहं वृणुतवो दास्यामि मनसि स्थितं भवत्कृतं मदीयं यत् स्तोत्रं प्रीतिप्रदं च तत्
भविष्यति न सन्देहः सर्वसिद्धिप्रदायकम् यं यमिच्छति तं तं वै दास्यामि स्तोत्रपाठतः पुत्रपौत्रादिकं सर्वं कलत्रं धनधान्यकं गजास्वादिकमत्यन्तं राज्यभोगादिकं ध्रुवं भुक्तिं मुक्तिं च योगं वै लभते शान्तिदायकं मारणोच्चाटनादिनी राजबन्धादिकं च यत् पठत्वां शृण्वतां नृणां भवेच्च बन्धहीनता एकविंशतिवारं यः श्लोकानेवैकविंशतीन् पठेच्च हृदि मां स्मृत्वा दिनादित्वेकविंशतिं न तस्य दुर्लभं किञ्चित् त्रिषु लोकेषु वै भवेत् असाध्यं साधयेन्मर्त्यः सर्वत्र विजयी भवेत् नित्यं यः पठति स्तोत्रं ब्रह्मभूतः स वै नरः तस्य दर्शनतः सर्वे देवाः पूता भवन्ति च। अथ श्री प्रदोषस्तोत्राष्टकम्। श्रीगणेशाय नमः। सत्यं ब्रवीमि परलोकहितं ब्रवीमि सारं ब्रवीम्युपनिषदृदयं ब्रवीमि संसारमुल्बणमसारमवाप्य जन्तोः सारोऽयमेश्वरपदाम्बुरुहस्य सेवा येनार्चयन्ति गिरिशं समये प्रदोषे येनार्चितं शिवमपि प्रणमन्ति चान्ये एतत्कथां श्रुतिपुटैर्न पिबन्ति मूढास्ते जन्म जन्म मनसु भवन्ति नरा दरिद्राः ये वै प्रदोषसमये परमेश्वरस्य कुर्वन्त्यनन्यमनसो घ्रिसरोजपूजां नित्यं प्रविद्य धनधान्यकलत्रपुत्र सौभाग्यसम्पदधिकास्त इहैव लोके कैलासशैलभुवने त्रिजगज्जनित्रीं गौरीं निवेश्य कनकाचितरत्नपीठे नित्यं विधातुमभिवाञ्छति शूलपाणौ देवः प्रदोषसमयेऽनु भजन्ति सर्वे वाग्देवी धृतवल्लकी शतमखो वेणुं दधस्पङ्कजौ स्तालोकेद्रकरो रमा भगवती गेयप्रयोगान्विता विष्णुः सान्द्रमृदङ्गवादनपुटैर्देवः समन्ता स्थितः सेवन्ति तमनुप्रदोषसमये देवं मृडानीपतिं गन्धर्वयक्षपतगोरगसिद्धसाध्य विद्याधरामरवराप्सरसां गणाश्च येन्ये त्रिलोकनिलया सहभूतवर्गः प्राप्ते प्रदोषसमये हरपार्श्वसंस्थः अतः प्रदोषे शिव एक एव पूज्योऽथ नान्ये हरिपद्मजाद्यः तस्मिन् महेशे विधने ज्यमाने सर्वे प्रसीदन्ति सुराधिनाथः एष ते तनयः पूर्व जन्मनि ब्रह्मणोत्तमः प्रतिगहर्वयोनिन्येन दानाद्यः सुकर्मभिः अतो दारिद्र्यमापन्नः पुत्रस्ते द्विजभामिनी तद्योपरिहारार्थं शरणं यातु शङ्करम्। अथ श्री प्रदोषस्तोत्रम्। जय देव जगन्नाथ जय शङ्कर शाश्वत जय सर्वसुराध्यक्ष जय सर्वसुरार्चित जय सर्वगुणातीत जय सर्ववरप्रद जय नित्यनिराधार जय विश्वम्भराव्यय जय विश्वेकवन्द्येश जय नागेन्द्रभूषण जय गौरीपते शम्भो जय चन्द्रार्धशेखर जय कोट्यर्कसङ्काश जयानन्तगुणाश्रय जय भद्रविरूपाक्ष जयाचिन्त्यनिरञ्जन जयनाथ कृपासिन्धो जय भक्तार्तिभञ्जन जय दुस्तर संसार
सागरोत्तारण प्रभो प्रसीद मे महादेव संसारार्तस्य विद्यतः सर्वपापक्षयं कृत्वा रक्ष मां परमेश्वर महादारिद्र्यमग्नस्य महापापहतस्य च महाशोकनिविष्टस्य महारोगातुरस्य च ऋणभारपतितस्य दह्यमानस्य कर्मभिः ग्रहे प्रपीड्यमानस्य प्रसीद मम शङ्कर दारिद्र्यः प्रार्थयेद्वेवं प्रदोषे गिरिजापतिम् आर्ताढ्यो वाथ राजावो प्रार्थयेद्वेवमीश्वरम् दीर्घमायुः सदारोग्यं कोशवृद्धिर्बलोन्नतिः ममास्तु नित्यमानन्दः प्रसादात् तव शङ्कर शत्रवः संक्षयं यान्तु प्रसीदन्तु मम प्रजः नश्यन्तु दस्यवो राष्ट्रे जनाः सन्तु निरापदः दुर्भिक्षमारिसन्तापः समं यान्तु महीतले सर्वसस्य समृद्धिश्च भूयात् सुखमया दिशः एवमाराधयेद्वेवं पूजान्ते गिरिजापतिं ब्राह्मणान् भोजयेत् पाश्च दक्षिणाभिश्च पूजयेत् सर्वपापक्षयकरी सर्वरोगनिवारिणी शिवपूजा मया ख्याता सर्वाभीष्टफलप्रदा। अथ श्री एकदन्त शरणागतिस्तोत्रम्। देवर्षय ऊचुः सदात्मरूपं सकलादिभूतं मयायिनं सोऽहमचिन्त्य बोधम् अनादिमध्यान्तविहीनमेकं तमेकदन्तं शरणं व्रजामः। अनन्तचिद्रूपमयं गणेशं मभेदभेदादिविहीनमाद्यं हृदि प्रकाशस्य धरं स्वधिस्थं तमेकदन्तं शरणं व्रजामः। समाधिस्थं हृदि योनिनां यं प्रकाशरूपेण विभातमेतं सदा निरालम्बसमाधिगम्यं तमेकदन्तं शरणं व्रजामः। स्वबिम्बभावेन विशालयुक्तां प्रत्यक्षमायां विविधस्वरूपां स्ववीर्यकं तत्र ददाति यो वै तमेकदन्तं शरणं व्रजामः। त्वदीयवीर्येण समर्थभूत स्वमायया सञ्चरितं च विश्वं तुरीयकं ह्यात्मप्रतीतिसंज्ञं तमेकदन्तं शरणं व्रजामः। त्वदीयसत्ताधरमेकदन्तं गुणेश्वरं यं गुणबोधितारं भजन्तमत्यन्तमजं त्रिसन्ध्यं तमेकदन्तं शरणं व्रजामः। ततस्त्वया प्रेरितनादकेन सुषुप्तिसंज्ञं रचितं जगत् वै समानरूपं ह्युभयत्र संस्थं तमेकदन्तं शरणं व्रजामः। तदेव विश्वं कृपया प्रभूतं द्विभावमादौ तमसा विभान्तम् अनेकरूपं च तथैकभूतं तमेकदन्तं शरणं व्रजामः। ततस्त्वया प्रेरितकेन सृष्टं बभूव सूक्ष्मं जगदेकसंस्थं सुसात्विकं स्वप्नमनन्तमाद्यं तमेकदन्तं शरणं व्रजामः। तदेव स्वप्नं तपसा गणेशं सुसिद्ध्यरूपं विविधं बभूव सदैकरूपं कृपया च तेद्य तमेकदन्तं शरणं व्रजामः।
त्वदाज्ञया तेन त्वया हृदिस्थं तथा सुसृष्टं जगदंशरूपं विभिन्नजाग्रन्मयमं प्रमेयं तमेकदन्तं शरणं व्रजामः। तदेव जाग्रद्दजसा विभातं विलोकितं त्वत्कृपया स्मृतेन बभूव भिन्नं च सदैकरूपं तमेकदन्तं शरणं व्रजामः। सदैव सृष्टिप्रकृतिस्वभात तदन्तरे त्वं च विभासि नित्यं धिया प्रदाता गणनाथ एकः तमेकदन्तं शरणं व्रजामः। त्वदाज्ञया भान्ति ग्रहाश्च सर्वे प्रकाशरूपाणि विभान्ति खेवै भ्रमन्ति नित्यं स्वविहारकार्या तमेकदन्तं शरणं व्रजामः। त्वदाज्ञया सृष्टिकरो विधाज्ञा त्वदाज्ञया पालक एकविष्णुः त्वदाज्ञया संहरको हरोऽपि तमेकदन्तं शरणं व्रजामः। यदाज्ञया भूमिजलेऽत्र संस्थे यदाज्ञयापः प्रवहन्ति नद्यः स्वतीर्थसंस्थश्च कृतः समुद्रः तमेकदन्तं शरणं व्रजामः। यदाज्ञया देवगणादिविस्था ददन्ति वै कर्मफलानि नित्यं यदाज्ञया शैलगणाः स्थिरा वै तमेकदन्तं शरणं व्रजामः। यदाज्ञया शेषधराधरो वै यदाज्ञया मोहप्रदश्च कामः यदाज्ञया कालधरोर्यमा च तमेकदन्तं शरणं व्रजामः। यदाज्ञया वाति विभाति वायुः यदाज्ञयाग्निर्जठरादिसंस्थः यदाज्ञयेदं सचराचरं च तमेकदन्तं शरणं व्रजामः। यदन्तरे संस्थितमेकदन्तं तदाज्ञया सर्वमिदं विभाति अनन्तरूपं हृदि बोधकं यः तमेकदन्तं शरणं व्रजामः। सुयोगिनो योगबलेन सान्ध्यं प्रकुर्वते कः स्तवनेन स्तोति अतः प्रणामेन सुसिद्धिदोस्तु तमेकदन्तं शरणं व्रजामः। कृत्समद उवाचः एवं स्तुत्वा गणेशानं देवाः समुनयः प्रभुं तुष्टिभावं प्रपद्यैव न नृत्युर्हसंयुतः सतानुवाच प्रीतात्मा देवर्षीणां स्त्वेन वै एकदंस्तो महाभागो देवर्षीन् भक्तवत्सलः। एकदन्त उवाच स्तोत्रेणाहं प्रसन्नोऽस्मि सुराः सर्षिगणाः किल वरदोऽहं वृणुतवो दास्यामि मनसि स्थितं भवत्कृतं मदीयं यत् स्तोत्रं प्रीतिप्रदं च तत् भविष्यति न सन्देहः सर्वसिद्धिप्रदायकं यं यमिच्छति तं तं वै दास्यामि स्तोत्रपाठतः पुत्रपौत्रादिकं सर्वं कलत्रं धनधान्यकं गजास्वादिकमत्यन्तं राज्यभोगादिकं ध्रुवं भुक्तिं मुक्तिं च योगं वै लभते शान्तिदायकं मारणोच्चाटनादिनी राजबन्धादिकं च यत् पठत्वां शृण्वतां नृणां भवेच्च बन्धहीनता एकविंशतिवारं यः
श्लोकानेवैकविंशतीन् पठेच्च हृदि मां स्मृत्वा दिनादित्वेकविंशतिं न तस्य दुर्लभं किञ्चित् त्रिषु लोकेषु वै भवेत् असाध्यं साधयेन्मर्त्यः सर्वत्र विजयी भवेत् नित्यं यः पठति स्तोत्रं ब्रह्मभूतः स वै नरः तस्य दर्शनतः सर्वे देवाः पूता भवन्ति च। अथ श्री प्रदोषस्तोत्राष्टकम्। श्रीगणेशाय नमः। सत्यं ब्रवीमि परलोकहितं ब्रवीमि सारं ब्रवीम्युपनिषदृदयं ब्रवीमि संसारमुल्बणमसारमवाप्य जन्तोः सारोऽयमेश्वरपदाम्बुरुहस्य सेवा येनार्चयन्ति गिरिशं समये प्रदोषे येनार्चितं शिवमपि प्रणमन्ति चान्ये एतत् कथां श्रुतिपुटैर्न पिबन्ति मूढाः ते जन्म जन्म मनसु भवन्ति नरा दरिद्राः ये वै प्रदोषसमये परमेश्वरस्य कुर्वन्त्यनन्यमनसो घ्रिसरोजपूजां नित्यं प्रविद्य धनधान्यकलत्रपुत्र सौभाग्यसम्पदधिकास्त इहैव लोके कैलासशैलभुवने त्रिजगज्जनित्रीं गौरीं निवेश्य कनकाचितरत्नपीठे नित्यं विधातुमभिवाञ्छति शूलपाणौ देवः प्रदोषसमयेऽनु भजन्ति सर्वे वाग्देवी धृतवल्लकी शतमखो वेणुं दधस्पङ्कजौ स्तालोकेद्रकरो रमा भगवती गेयप्रयोगान्विता विष्णुः सान्द्रमृदङ्गवादनपुटैर्देवाः समन्ताः स्थिताः सेवन्ति तमनुप्रदोषसमये देवं मृडानीपतिं गन्धर्वयक्षपतगोरगसिद्धसाध्य विद्याधरामरवराप्सरसां गणाश्च येन्ये त्रिलोकनिलया सहभूतवर्गः प्राप्ते प्रदोषसमये हरपार्श्वसंस्थाः अतः प्रदोषे शिव एक एव पूज्योऽथ नान्ये हरिपद्मजाद्यः तस्मिन् महेशे विधने ज्यमाने सर्वे प्रसीदन्ति सुराधिनाथः एष ते तनयः पूर्व जन्मनि ब्रह्मणोत्तमः प्रतिगहर्वयोनिन्येन दानाद्यः सुकर्मभिः अतो दारिद्र्यमापन्नः पुत्रस्ते द्विजभामिनी तद्योपरिहारार्थं शरणं यातु शङ्करम्। अथ श्री प्रदोषस्तोत्रम्। जय देव जगन्नाथ जय शङ्कर शाश्वत जय सर्वसुराध्यक्ष जय सर्वसुरार्चित जय सर्वगुणातीत जय सर्ववरप्रद जय नित्यनिराधार जय विश्वम्भराव्यय जय विश्वेकवन्द्येश जय नागेन्द्रभूषण जय गौरीपते शम्भो जय चन्द्रार्धशेखर जय कोट्यर्कसङ्काश जयानन्तगुणाश्रय जय भद्रविरूपाक्ष जयाचिन्त्यनिरञ्जन जयनाथ कृपासिन्धो जय भक्तार्तिभञ्जन जय दुस्तरसंसार सागरोत्तारण प्रभो प्रसीद मे महादेव संसारार्तस्य विद्यतः सर्वपापक्षयं कृत्वा रक्ष मां परमेश्वर महादारिद्र्यमग्नस्य महापापहतस्य च महाशोकनिविष्टस्य महारोगातुरस्य च ऋणभारपतितस्य दह्यमानस्य कर्मभिः ग्रहे प्रपीड्यमानस्य प्रसीद मम शङ्कर दारिद्रः प्रार्थयेद्वेवं प्रदोषे गिरिजापतिम् आर्थाढ्यो वाथ राजावो प्रार्थयेद्वेवमीश्वरं
दीर्घमायुः सदारोग्यं कोशवृद्धिर्बलोन्नतिः ममास्तु नित्यमानन्दः प्रसादात् तव शङ्कर शत्रवः संक्षयं यान्तु प्रसीदन्तु मम प्रजः नश्यन्तु दस्यवो राष्ट्रे जनः सन्तु निरापदः दुर्भिक्षमारिसन्तापः समं यान्तु महीतले सर्वसस्य समृद्धिश्च भूयात् सुखमया दिशः एवमाराधये द्वेवं पूजान्ते गिरिजापतिं ब्राह्मणान् भोजयेत् पाश्चा दक्षिणाभिश्च पूजयेत् सर्वपापक्षयकरी सर्वरोगनिवारिणी शिवपूजा मया ख्याता सर्वाभीष्टफलप्रदा।